श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं त्रिषष्टितमः सर्गः। तस्य राक्षसराजस्य निशम्य परिदेवितं कुम्भकर्णो बभाषेदं वचनं प्रज्जहासः। दृष्टो दोषो हि योऽस्माभिः पुरा मन्त्रविनिर्णय हितेष्वनभियुक्तेन सोऽयमासादितस्त्वया शीघ्रं क्लवभ्ययुपेतं त्वां फलं पापस्य कर्मणः। निरयेष्वेव पतनं यथा दुष्कृतकर्मणः प्रथमं वै महाराज कृत्य मेदत चिन्तितं केवलं वीर्यदर्पेण नानुबन्धो विचारितः। यः पश्चात् पूर्वकार्याणि कुर्याद्दैश्वर्यमास्थितः पूर्वं चोत्तरकार्याणि न सदे वेदनयानयौ। देशकालविहीनानि कर्माणि विपरीतवत् क्रियमाणानि दुष्यन्ति हविंश्य प्रय तेष्विव त्रयाणां पञ्चदा योगं कर्मणां यः प्रपद्यते सचिवै समयं कृत्वा स सम्यक् वर्तते पति। यथागमं च यो राजा समयं च चिकीर्षति बुध्यते सविचैर् बुद्ध्या सुहृदक्षानुपश्यति। धर्ममर्थं हि कामं वा सर्वान् वा रक्षसाम्पते भजते पुरुषः काले त्रीणि द्वन्द्वानि वा पुनः त्रिषु चैत्रेषु यच्छ्रेष्ठं श्रुत्वा तन्नावबुध्यते राजा वा राजमार्गो वा राजमात्रो वा व्यर्थं तस्य बहुश्रुतम् उपप्रधानं सान्त्वं च भेदं काले च विक्रमं योगं च रक्षसां श्रेष्ठ तावुभौ च नयानयौ। काले धर्मात् कामान्यः सम्मन्त्र्य च सचिवैः सह निषेवितात्मवाल्लोके न स व्यसनमाप्नुयात् हितानुबन्ध मालोक्य कुर्यात् कार्यमिहात्मनः। राजा महार्थतत्त्वज्ञैः सचिवैर्बुद्धिजीविभिः अनाभिज्ञाय शास्त्रार्थान् पुरुषा पशु बुद्धयः प्रागल्भ्याद् वक्तुमिच्छन्ति मन्त्रिष्वभ्यन्तरीकृताः अशास्त्रविदुषां तेषां कार्यं नाभिहितं वचः। अर्थशास्त्रनभिज्ञानम् अभिज्ञानां विपुलां श्रियमिच्छताम् अहितं च हिताकारं दाष्ट्र्या जलपन्ति च ये नराः। अवश्यं मन्त्रबाह्यास्ते कर्तव्या कृत्यं दूपकाः विनाशयन्ते भर्तारं सहिता शत्रुभिर्बुधैः विपरीतानि कृत्यानि कारयन्तीह मन्त्रिणः। तान् भर्ता मित्रसङ्काशान् अमित्रान् मन्त्रनिर्णये व्यवहारेण जानीयात् सचिवानुपसंहितान् चपल्येह कृत्यानि सहसानुप्रधावतः क्षिप्रमन्ये प्रपद्यन्ते क्रौञ्चस्य स्वमिव द्विजाः। यो हि शत्रुमवज्ञाय आत्मानं नाभिरक्षसि आत्मानं नाभिरक्षति अवाप्नोति हि सोऽनर्थान् रथाना च व्यवरोप्यते यदुक्तमिह ते पूर्वं प्रियया मेनुचेन च तदेव नोहितं वाक्यं यथेच्छसि तथा कुरु। तत्तु श्रुत्वा दशग्रीवः कुम्भकर्णस्य भाषितम् भ्रुकुटिं चैव सञ्चक्रे क्रुद्धश्चैनमभाषत मान्यो गुरुरिवाचार्यः किं मां त्वमनुशाससे किमेवं वाक्यश्रवं वाक्श्रवं कृत्वा यदुक्तं तद्विधीयतां विभ्रम चित्तमोहाद्वा बलवीर्याश्रमेण वा नाभिपन्नमिदानीं यद् व्यर्था यतस्त पुनः कथा।
अस्मिन् काले तु यदुक्तं नदिदानीं विचिन्त्यतां गतं तु तानुशोचन्ति नानुशोचन्ति गतं तु गतमेव हि ममापनजय ममापनयजयं यजं दुःखं विक्रमेण समीकुरु यदि कलव यदि कलवस्ति मे स्नेहो विक्रमं वाधिगच्छति गच्छसि यदि कार्यं ममैतत्ते हृदि कार्यतमं मतं सुहृदो विपन्नार्थं दीनमभ्युपपद्यते सबुद्धिर्योपनीतेषु साहाय्यायोपकल्पते तमतैवं ब्रुवाणं स वचनं धीरदारुणं रुष्टो यमिति विज्ञाय शनैश्लक्षणमुवाचः अतीव हिम समालक्ष्य भ्रातरं क्षभितेन्द्रियम् कुम्भकर्णक्षणैर्वाक्यं बभाषे परिसान्त्वयन् शृणु राजन्नवहितो मम वाक्यमरिन्दम अलं राक्षसराजेन्द्र सन्तापमुपपद्यते रोषं च सम्परित्यज्य स्वस्थो भवितुमर्हसि नैतन्मनसि कर्तव्यं मयि जीवति पार्थिव तमहं नाशयिष्यामि यत्कृते परितप्यते अवश्यं च हितं च वाच्यं सर्वावस्थां गतं मया बन्धुभावादभिहितं भ्रातृस्नेहाच्च पार्थिव सदृशं यच्च कालेऽस्मिन् कर्तुं स्नेहेन बन्धुना शत्रूणां कदनं पश्य क्रियमाणं मया रणे अद्य पश्य महाबाहो गया समर मूर्धनि हतेरा मे सह भ्रात्रा ध्रुवन्तीं हरिवाहिनीम् अद्य रामस्य तद्दृष्ट्वा मया नीतं रणाच्छिरः सुखी भव महाबाहो सीता भवतु दुःखिता अद्य रामस्य पश्यन्तु निधनं सुमहत्प्रियं लङ्कायां राक्षसा सर्वे एते निहत बान्धवाः अद्य शोकपरीतानं स्वबन्धुवद शोचिनां शत्रोर्युधिनिशाशेन विनाशेन करोभ्यश्रुम प्रमार्जिनिम् प्रमार्जनम् अद्य पर्वत सङ्काशं ससूर्यमिव तोयदं विकीर्णं पश्य समरे सुग्रीवं प्लवगेश्वरं कथं च राक्षसैर् राक्षसैरभिर्मया मया च परिसान्त्वितः जिगांसुभिर् दाशरथिं व्यतस्ते व्यतसे त्वं सनाद सदा नघ मानिहत्य किल त्वां हि निहनिष्यामि राघवः नाहमात्मनि सन्तापं गच्छेयं राक्षसाधिप कामं त्विदानीमपि मां व्याधिशत्वं परन्तप न परप्रेक्षगीयस्ते युद्धाया तुलविक्रमः अहमुत्साहयिष्यामि शत्रून्स्तव महाबलान् यदि शक्रो यदि यमो यदि पावकमारुतौ तानहं योधयिष्यामि कुबेरवरुणावपि गिरिमात्र शरीरस्य शितशूलधरस्य मे नर्दतस्तीक्ष्णतं दंश्रस्य वैपुरन्दर अथवा त्यक्तशस्त्रस्य मृद्गतस्तरसा रिपून् न मे प्रतिमुखः कश्चित् स्थातुं शक्तो जिजीवुषुः नैव शक्त्या न गदयो नासीना निशितैः शरैः हस्ताभ्याम् अव संरभ्य हरिष्यामि स वाज्रिणं यदि मे मुष्टिवेगं स राघवोऽद्य सहिष्यति ततः पास्यन्ति बाणौगा रुधिरं राघवस्य मे चिन्तया तप्यसे राजन् किमर्थं मयि तिष्ठति सोऽहं शत्रुविनाशाय तव निर्यातु
मुद्यतः मुञ्च रामाद्भयं घोरं निहनिष्यामि संयुगे राघवं लक्ष्मणं चैव सुग्रीवं च महाबलं हनुमन्तं च रक्षोग्रं येन लंका प्रदीपिता हरीश भक्षयिष्यामि संयुगे समुपस्थिते असाधारणमिच्छामि तव दातुं महद्यशः यदि चेन्द्राभयं राजन् यदि चापि स्वयंभुवः ततोऽहं नाशयिष्यामि नैशं तव स इवांशुमान् अपि देवा शयिष्यन्ते मयि क्रुद्धे महीतले यमं च शमयिष्यामि भक्षयिष्यामि पावकम् आदित्यं पातयिष्यामि सनक्षत्रं महीतले शतक्रतुं वदिष्यामि पास्यामि वरुणालयं पर्वतान् चूर्णयिष्यामि धारयिष्यामि मेदिनीं दीर्घकालं प्रसुप्तस्य कुम्भकर्णस्य विक्रमम् अद्य पश्यन्तु भूतानि भक्ष्यमाणानि सर्वशः न त्विदं त्रिविधं सर्वम् आहारे मम पूर्यते वदेन ते दाशरथे सुखावहं सुखं समाहर्तुमहं व्रजामि निहत्य राम सह लक्ष्मणेन खादामि सर्वान् हरियूत मुख्यान् रमस्य राजन् पिब चाद्य वारुणीं कुरुष्व कृत्यानि विनीय दुःखं मयाद्य रामे गमिते यमक्षयं चिराय सीता वशगा भविष्यति। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्रिषष्टितमः सर्गः।